अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहा भक्तिरवाप्यते एतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता वृत्तिसंसारसागरात् भवामि न चिरात् पार्थ చూపించేదా స్వామి కంటిన్యూ చేసి చెప్పండి. మయ్యా వేసిత చేతస मय्या वेशितचेतसां मय्येव मन आदस्व मयि बुद्धिं निवेशय निवशिष्यति मय्येव अत ऊर्ध्वं न संशयः अत चित्तं समादातु तथैव मयि स्थिरम् अभ्यासेन मत्तोऽसि।